नमो नमः मित्राणि। एकं सुप्रसिद्धं सुभाषितम् अस्ति एवं पृथिव्यां त्रीणि रत्नानि जलम् अन्नं सुभाषितम् मुद्रे पाषाणखण्डेषु रत्नसंज्ञा विधीयते। अर्थात पृथ्वी पर जल, अन्न और सुभाषित ये तीन रत्न है, किंतु परंतु मूढ़ लोग पत्थर के टुकड़े को रत्न संज्ञा से पहचानते हैं। पृथिव्यां कति रत्नानि सन्ति। पृथिव्यां कति रत्नानि सन्ति। पृथिव्यां त्रीणि रत्नानि सन्ति। पृथिव्यां कानि त्रीणि रत्नानि सन्ति। पृथिव्यां जलम् अन्नं सुभाषितं च त्रीणि रत्नानि सन्ति। त्रीणि रत्नानि कुत्र सन्ति। त्रीणि रत्नानि कुत्र सन्ति। पृथिव्यां त्रीणि रत्नानि सन्ति। पृथिव्यां त्रीणि रत्नानि सन्ति। मूढाः कं रत्नं कथयन्ति। मूढाः पाषाणखण्डं रत्नं कथयन्ति। कं रत्नसंज्ञा दीयते। मूढैः रत्नसंज्ञा दीयते। पाषाणखण्डं किं कथयन्ति मूढाः। मूढाः पाषाणखण्डं रत्नानि कथयन्ति। पाषाणखण्डानि एव रत्नानि के कथयन्ति। पाषाणखण्डानि एव रत्नानि मूढैः कथयन्ति। यदि भवद्भ्यः लघुचलच्चित्रं रोचते तर्हि टिप्पणीं कुर्वन्तु। धन्यवादः।